अथ चतुष्षष्टितमः सर्गः। सतीनो दीनया वाचा लक्ष्मणं वाक्यमब्रवीत्। शीघ्रं लक्ष्मण जानीहि गत्वा गोदावरीं नदीम्। अपि गोदावरीं सीता पद्मान् यानयितुं गता। एवमुक्तस्तु रामेण लक्ष्मणः परवीरः। नदीं गोदावरीं रम्यां जगाम लघुविक्रमः। तां लक्ष्मणस्तीरवतीं विचित्वा राममब्रवीत्। नैनां पश्यामि तीर्थेषु क्रोशतो न शृणोति मे। कं नु वा देशमापन्ना वैदेही क्लेशनाशिनी। न ह्याहं वेद तं देशं यत्र सा जनकात्मजा। लक्ष्मणस्य वचः श्रुत्वा दीनः सन्तापमोहितः। रामः समभिचक्राम स्वयं गोदावरीं नदीं। तामुपस्थितो रामः क्व सीतेत्येवमब्रवीत्। भूतानि राक्षसेन्द्रेण वधार्केण कृतामिति। न तां शशंसु रामाय तथा गोदावरी नदीं। ततः प्रबोधिता भूतैः शंस चास्मै प्रियामिति। न तु साभ्यवदत् सीतां पृष्टा रामेण शोचता। रावणस्य तु तद्रूपं कर्माणि च दुरात्मनः। ध्यात्वा भयात्तु वैदेहीं सा नदी न शशंसताम्। निराशस्तु तया नद्या सीताया दर्शने कृतः। उवाच रामः सौमित्रीं सीता दर्शनकर्षितः। एषा गोदावरी सौम्य किञ्चिन्न प्रतिभाषते। किं नु लक्ष्मण वक्ष्यामि समेत्य जनकं वचः। मातरं चैव वैदेह्या विना तामहमप्रियम्। या मे राज्यहीनस्य वने वन्येन जीवितः। सर्वं व्यपनयेश्चोकं वैदेही क्वनु सा गता। नातिपक्षविहीनस्य राजपुत्रीमपश्यतः। मन्ये दीर्घा भविष्यन्ति रात्रयो मम जाग्रतः। मन्दाकिनीं जनस्थानमिमं प्रस्रवणं गिरिं। सर्वाण्यनुगच्छामि यदि सीता हि तृष्यते। एते मृगा महावीर्या मामीक्षन्ते मुहुर्मुहुः। वक्तुकामा इव हि मे इङ्गितान्युपलक्ष्ये। तांस्तु दृष्ट्वा नरव्याघ्रो राघवः प्रत्युवाचः। क्व सीतेति निरीक्षन् त्वयि बाष्पसंवृद्धया दृशा। एवमुक्ता नरेन्द्रेण ते मृगाः सहसोत्थिताः। दक्षिणाभिमुखाः सर्वे दर्शयन्तो नभस्थलं। मैथिली क्रियमाणा सातिशं यामन्वपद्यता। तेन मार्गेण धावन्तो निरीक्षन्ते नराधिपम्। येन मार्गं च भूमिं च निरीक्षन्ते स्म ते मृगाः। पुनर्नदन्तो गच्छन्ति लक्ष्मणेनोपलक्षिताः। तेषां वचन सर्वस्वं लक्षयामास चेङ्गितम्। उवाच लक्ष्मणो ज्येष्ठं धीमान् भ्रातरमार्तवतु। क्व गतेति त्वया पृष्टा यथेमे सहसोत्थिताः। दर्शयन्ति क्षितिं चैव दक्षिणां च दिशं मृगाः। साधु गच्छावहे देव दिशमेतां कि नैऋतिं। यदि स्यादागमः कश्चिदार्यावासाथ लक्ष्यते। भाडमित्येव काकुत्स्थः प्रस्थितो दक्षिणां दिशं। लक्ष्मणानुगतः श्रीमान् वीक्षमाणो वसुन्धराम्। एवं सम्भाषमाणौ तावन्योन्यं भ्रातरावुभौ। वसुन्धरायां पतितपुष्पमार्गमपश्यताम्। तां पुष्पवृष्टिं पतितां दृष्ट्वा रामो महीतले। उवाच लक्ष्मणं वीरो दुःखितो दुःखितं वचः। अभिजानामि पुष्पाणि तानि मानीक लक्ष्मण।
पिनत्तानीह वैदेह्या मया दत्तानि कानने मन्ये सूर्यश्च वायुश्च मेधिनी च यशस्विनी अभिरक्षन्ति पुष्पाणि प्रकुर्वन्तो मम प्रियम्। एवमुक्त्वा महाबाहुं लक्ष्मणं पुरुषर्षभः उवाच रामो धर्मात्मा गिरिं प्रस्रवणाकुलम्। कश्चित् क्षितिभृतां नाथ दृष्ट्वा सर्वाङ्गसुन्दरीं रामारम्ये वनोद्देशे मया विरहिता त्वया। क्रुद्रो ब्रवीद्गिरिं तत्र सिंहक्षुद्रमृगं यथा तां हेमवर्णां हेमाभां सीतां दर्शय पर्वता। यावत्सानूनि सर्वाणि न ते विध्वंसयाम्यहम्। एवमुक्तस्तु रामेण सर्वतो मैथिलीं प्रति संसन्निवततः सीतां न दर्शयत राघवे। ततो दाशरथी राम उवाच च शिलोश्चयं मम बाणाग्निनिर्दग्धो भस्मीभूतो भविष्यसि। असेव्यः सततं चैव निस्तृणद्रुमपल्लवः इमां वासरितं चाद्य शोषयिष्यामि लक्ष्मण। यदि न ख्याति मे सीतामार्यां चन्द्रनिभाननाम्। एवं स ऋषितो रामो दिदक्षन्निव भचक्षुषां ददर्श भूमौ निष्क्रान्तं रामसस्य पदं महतो। त्रस्ताया रामकाङ्क्षिण्याः प्रधावन्त्या इतस्ततः राक्षसेनानुवृत्तायां मैथिल्याश्च पदान् यथा। ससमीक्ष परिक्रान्तं सीतया राक्षसस्य च भग्नं धनुश्च तोणी च विकीर्णं बहुधा रथं। सम्भ्रान्तहृदयो रामः सशंस भ्रातरं प्रियं। पश्य लक्ष्मणवैदेह्याः शीर्णाः कनकबिन्धवः भूषणानां हि सौमित्रे माल्यानि विविधानि च। तप्तबन्धुनिकाशैश्च चित्रैः क्षतजबिन्दुभिः आवृतं पश्य सौमित्रे सर्वतो धरणीधरम्। मन्ये लक्ष्मणवैदेही राक्षसैः कामरूपिभिः भित्वा भित्वा विभक्ता वा भक्षिता वा भविष्यति। तस्या निमित्तं वैदेह्या द्वयोर्विवदमानयोः बभूव युद्धं सौमित्रे घोरं राक्षसयोर्गृहा। मुक्तामणिमयं चेदं तपनीय विभूषितं धरण्यां पतितं सौम्यकस्य भग्नं महाधनुः। तरुणादित्यसङ्कासं वैढूर्यगुणिकाचितं विशीर्णं पतितं भूमौ कवचं कस्य काञ्चनं। छत्रं शतशलाकं च दिव्यमाल्योपशोभितं भग्नदण्डमिदं कस्य भूमौ सम्यक् निपातितं। काञ्चनोरश्च दाश्चीमि पिशाचवदनाकराः भीमरूपा महाकायाः कश्यपा निहतारणे। दीप्तपावकसङ्कासो द्युतिमान् समरध्वजः अपविद्धश्च भग्नश्च कस्य साङ्क्रामिको रथः। रथाक्षमात्रा विसिकास्तपनीय विभूषणाः कस्येमेऽपि हता बाणाः प्रकीर्णा घोरकर्मणः। शरावरौ शरैः पूर्णौ विध्वस्तौ पश्य लक्ष्मण। प्रतोदाभिषु हस्तो वै कस्यायं सारथिर्हतः। कस्येमौ पुरुषव्याघ्रशयाते निहतौ युति चामरग्राहिणौ सौर्य सोष्णीशमणिकुण्डलौ। पदवी पुरुषस्यैषा व्यक्तं कस्यापि रक्षसः। वैरं शतगुणं पश्य ममेदं जीवितान्तकम्। सुघोरहृदयैः सौम्यराक्षसैः कामरूपिभिः कृता मृता वा सीता सा भक्षिता वा तपस्विनी।
न धर्मस्त्रायते सीतां क्रियमाणं महावने भक्षितायां कि वैदेह्यां कृतायामपि लक्ष्मण के हि लोके प्रियं कर्तुं शक्ताः सौम्यमहेश्वराः कर्तारमपि लोकानां सूरं करुणवेदिनम् अज्ञानादवमन्येरन् सर्वभूतानि लक्ष्मण मृदुं लोकहिते युक्तं तान्तं करुणवेदिनं निर्वीर्य इति मन्यन्ते नूनं मां त्रिदशेश्वराः मां प्राप्य हि गुणो दोषः संवृत्तः पश्य लक्ष्मण अत्यैव सर्वभूतानां रक्षसामभवाय च संहृत्यैव शशिस्योष्णां महान् सूर्य इवोदितः संहृत्यैव गुणान् सर्वान् मम तेजः प्रकाशते नैव यक्षा न गन्धर्वा न पिशाचा न राक्षसाः किं नरा वा मनुष्या वा सुखं प्राप्स्यन्ति लक्ष्मण ममास्त्रबाणसम्पूर्णमाकाशं पश्य लक्ष्मण निस्सम्पातं करिष्यामि ह्यद्य त्रैलोक्यचारिणाम् संनिरुद्धग्रहगणमावारितनिशाकरं विप्रणष्टानलमरुद्भास्करद्युतिसंवृतं विनिर्मथितशैलाग्रं शुष्यमाणजलाशयं ध्वस्तद्रुमलतागुल्मं विप्रणासितसागरं त्रैलोक्यं तु करिष्यामि संयुक्तं कालकर्मणा न तां कुशलिनीं सीतां प्रदास्यन्ति ममेश्वराः अस्मिन् मुहूर्ते सौमित्रे मम द्रक्ष्यन्ति विक्रमं नाकाशमुत्पतिष्यन्ति सर्वभूतानि लक्ष्मण मम चापगुणोन्मुक्तैर्बाणजालैः नरन्तरम् अद्वितं मम नाराचैर्वस्तभ्रान्तमृगद्विजं समाकुलममर्यादं जगत्पश्चाद्य लक्ष्मण आकर्णपूर्णैभिरिषुभिर्जीवलोकं दुरावरैः करिष्ये मैथिलीकेतुरपि साचमराक्षसं मम रोषप्रयुक्तानां सायकानां बलं सुराः द्रक्ष्यन्त्यद्य विमुक्तानामतिदूरातिगामिनां नैव देवा न दैतेया न पिशाचा न राक्षसाः भविष्यन्ति मम क्रोधात् त्रैलोक्ये विप्रणासिते देवदानवयक्षाणां लोकाये रक्षसामपि बहुधा न भविष्यन्ति बाणौकैः सकलीकृताः निर्मर्यादानि मान् लोकान् करिष्याम्यद्य सायकैः कृतां मृतां वा सौमित्रे न दास्यन्ति ममेश्वराः तथा रूपं हि वैदेहीं न दास्यन्ति मयदि प्रियां नाशयामि जगत्सर्वं त्रैलोक्यं सचराचरम् इत्युक्त्वा रोषता प्राक्षो रामो निष्पीड्य कार्मुकं शरवाधाय सन्दीप्तं घोरमासी विशोपमं सन्धाय धनुषे श्रीमान् रामः परपुरञ्जयः युगान्ताग्निरिव क्रुद्ध इदं वचनमब्रवीत् यथा चरा यथा मृत्युर्यथा कालो यथा विधिः नित्यं न प्रतिहन्यन्ते सर्वभूतेषु लक्ष्मण तथाहं क्रोधसंयुक्तो न निवार्योऽस्मि सर्वदा पुरेव मे चारुदती मनिन्दितां दिशन्ति सीतां यदि नाद्य मैथिलीं सदैव गन्धर्वमनुष्यपन्नगं जगत्सशैलं परिवर्तयाम्यहम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे 64तमः सर्गः।